भक्तश्रीसरसि जले तरलितभ्रूवल्लिकल्लोलिते कालीं न ददति कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्रामलपुण्डरीकककुहना का पाण्डित्यमाभिभ्रती कामाक्षास्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यम् बाधितबन्धुजीवमधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्षा हृदयं प्रसादयतु मे सा मन्दः सप्रभा द्रुह्यन्ती तमसे मुहुक्कुमुदुनी साहाय्यमाभिभ्रती यान्ति चन्द्रकिशोरशेखरवपुः सौधाङ्गने प्रेङ्खनं ज्ञानां भोनिद्विवीचिकां सुमनसां कूलङ्कषा कुर्वती कामाक्ष्यास्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातु कर्दमरुचा कल्माशता बिभ्रती हंसौघैरिव कुर्वती परिचितं हारीकृतैर्मौक्तिकैः मक्षो जन्म तुषारशैलकटके सञ्चारमातन्वती कामाक्षा मृदुलस्मितद्युतिमयी भागीरथी भासते कम्बोर्वंशपरम्परा इव कृपा सन्तानवल्लीभुवः सम्पुल्लस्तबका इव प्रसुमरा मूर्ताः प्रसादा इव वाग् पीयूषकना इव त्रिपथगा पर्याय भेदा इव भ्राजन्ते तव मन्दः सकिरणाः काञ्चीपुरी नायिके